अथ सर्वमङ्गलस्तोत्रम्। स्वामिनारायणं कृष्णं भक्तिधर्मात्मजं भुवि प्रादुर्भूतमहं वन्दे पातुं सद्धर्ममासुरा। कलौ घोरेऽपि यद्भक्तोऽष्टाङ्गयोगश्रमं विना सद्यः समाधौ तद्धाम गोलोकादिसमीक्षते। यन्नामोच्चारणादेव मलौघाः कलिसम्भवाः सद्य एव विनश्यन्ति तमीडे धर्मनन्दनम्। नाम्नां सहस्रं तस्याहं ब्रुवे सत्सङ्गि जीवनात् उद्धृतं यस्य पाठेन सर्वं तत्पठितं भवेत्। अस्य श्री सर्वमङ्गलाख्यस्य श्रीहरिनामसहस्रस्तोत्रस्य धर्मनन्दनः श्रीहरिर्देवता धर्मप्रिय इति बीजं नैष्ठिकेन्द्र इति शक्तिः भक्तिपोषक इति कीलकम्। मम सकलमनोरथसिद्ध्यर्थे जपे विनियोगः। अथ करन्यासः। ॐ श्रीहरये नमोऽङ्गुष्ठाभ्यां नमः। ॐ कृष्णाय नमस्तर्जनेभ्यां नमः। ॐ हरिकृष्णाय नमो मध्यमाभ्यां नमः। ॐ नीलकण्ठाय नमो नामिकाभ्यां नमः। ॐ नारायणाय नमः कनिष्ठिकाभ्यां नमः। ॐ स्वामिनारायणाय नमः करतलकरपृष्ठाभ्यां नमः। अथ षडङ्गन्यासः। ॐ श्रीहरये नमः हृदयाय नमः। ॐ कृष्णाय नमः शिरसे स्वाहा। ॐ हरिकृष्णाय नमः शिखायै वषट्। ॐ नीलकण्ठाय नमः कवचाय हुम्। ॐ नारायणाय नमः नेत्राभ्यां वौषट्। ॐ स्वामिनारायणाय नमोस्त्राय फट्। अथ ध्यानम्। श्रीमच्छारदपूर्णचन्द्रविलसत्स्मेराननं श्रीहरिं तुङ्गे पीठवरे स्थितं परिवृतं सद्भक्तवृन्दैर्यथा ताराभिर्विदुमर्चमानमुरुधातैश्चन्दनैः कौसुमे हारैः शेखरपङ्क्तिभिश्च हृदये शुक्लाम्बरं चिन्तये। स्वामी ब्रह्म परब्रह्म श्रीकृष्णः पुरुषोत्तमः ब्रह्मधामा वासुदेव ईशेशो दिव्यविग्रहः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। सुव्रतात्मा जगन्नाथ इष्टदः करुणानिधिः प्रतापसिंह शरणं शतानन्दवरप्रदः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। नारायणो नरसखो बदरीशस्तपः प्रियः स्वधर्मस्थो मुनिध्येयो महर्षि गणपूजितः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। अधर्मवैरी दुर्वासः सप्तधर्माद्यनुग्रहः धर्मावतारो धर्मात्मा भक्तिधर्मानुशासनः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। रामानन्दो जनानन्द औद्धवाध्व प्रवर्तकः विष्णुयागप्रियो भक्ति धर्माराधित ईश्वरः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। वृन्दावनेन्दुर्वरदो मुनिसङ्गहितावहः द्रव्यर्तिहर्ता विघ्नेशो धर्मसङ्कष्टनाशनः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। भक्तिधर्मात्मजो भूमा भक्तिधर्मतपःफलम् सावर्णिगोत्रतिलको मध्वाद्यनवमी जनुः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। जनमङ्गलदिव्याङ्गो नराकृतिरलौकिकः भूतलानन्दजनको द्विजेन्द्रकुलभूषणम्। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। रामप्रिय। प्रतापा वरजो हनूमदभिरक्षितः। हरिकृष्णो हरिकृष्णो नीलकण्ठो वृषात्मजः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। श्रीवृन्दलालितो भक्ति नन्दनः प्रियदर्शनः। हरिप्रसाद हर्षाब्धि धर्मपत्निस्तनन्धयः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। क्रीडबालव्रजानन्द काली दत्तमदापनुत। इच्छा रामाग्रजो योध्यावासो बाल्यमनोहरः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। सरयूनियतस्नानः सीतारामेक्षणोत्सुकः। प्रदक्षिणीकृतायोध्यः करात्तजपमालिकः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। दर्शनीयोर्ध्वतिलकः पुराणश्रवणादरः। वर्णीव्रतधरो दान्तो गुरुभक्त उदारधिः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। अधीताखिल सच्छास्त्रः सामगो निरहङ्कृतिः। प्रसूपदिष्ट साङ्गात्म भक्तिरज्ञानहारकः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। पितृप्रत्थात्मविज्ञानः पितृदिव्यगतिप्रदः। निराशस्तीव्रवैराग्य सन्तप्तगृहबान्धवः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। कर्णिवेशो महासत्त्वः स्वजनाज्ञातनिर्गमः। हंसलम्बितसच्छास्त्रसारोद्वाराल्पपुस्तकः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। गणेशस्मरणस्तीर्णः सरयूर्दैत्यमोहनः। वनवासरुचिश्राद्धो विप्रेन्द्रो नैष्ठिकाग्रणिः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। हिमाद्रिसानुचरणो निर्भयो भीतभैरवः। निःशङ्कसंस्थो हनुमत् दत्तस्वादुफलाशनः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। कुलहाश्रमवासोऽर्कप्रीणनोऽर्कसमीक्षणः। ऊर्ध्वदोरेकपादस्थो विस्मापिततपोधनः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। कुशो महातपाशुद्धो भक्तिधर्म निषेवितः। गोपालयोगि सम्प्राप्तः साङ्गयोगोऽतिधैर्यवान्। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। योगक्रियापटुकर्ता कृतज्ञो भूरितीर्थकृतः। ब्रह्मात्मसंस्थितिः शान्तः सिद्धवल्लभपूजितः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। गोपालरक्षकः सिद्धः दर्पहा मान्त्रिकार्चितः। तैलङ्गविप्रदोषघ्न कृत्याभीषणदर्शनः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। विवेकमानः कालभैरवत्रासदेक्षणः। जगन्नाथपुरावास आसुरावेशरुद्विभुः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। धार्मिको सुरगुर्वोघोच्छेदहेतुर्विक्रियः। सत्रधर्मार्चितः कान्तः स्वप्रतापक्षितासुरः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। नानातीर्थकृतावास प्रावृढभ्रावकाशकृत। ग्रीष्मसाधितपञ्चाग्नि शिशिराम्बुस्थितिः शुचिः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। निर्मानो निर्ममो स्नेहो निष्कामो निर्जितेन्द्रियः। जितनिद्रो जितक्रोधो निर्मदो निःस्पृहोच्चलः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। वृक्षव्रती सत्यवादी क्षमी धमनि सन्ततः। जितत्रवस्तो मेधावी। दम्भहीनस्तपोधनः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। उपवीती वल्पवासास्तरुमूलनिकेतनः। अहिंसवृत्तिस्तेजस्वी निर्निमेषविलोचनः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। धनुर्मुक्तेषु गमनो ब्रह्मदर्शी महामतिः। अयाचितारिताहारो निर्द्वन्द्वो निष्परिग्रहः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। वायवाहारो जलाहारो मिताहारो क्षताङ्गकः। ज्ञानी ज्ञानी जितस्वाद प्रत्याहारहठोस्मयः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। पावनस्थैर्तिकगुरुः वर्णिराजो दयाकरः। जटी कौपीनवसन शालग्रामतृषाहरः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। शिवाप्तसक्तुरक्षोभ्यो निस्सङ्गोऽध्यात्मवित्तमः। सदा समाधिरानन्दी निर्दोषो दोषनाशनः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। कान्तारगतिरेकाकी सर्वसाधुगुणालयः। जैतिहस्तीर्थधर्मज्ञ तीर्थस्थाधर्मनाशनः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। अनादृतवपुसौख्य प्राणायामपरोव्रती। ऋषिवृत्तिर्मुनिर्मौनी निर्विकल्पोऽल्पभाषणः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। वस्त्रपूतोदकपिबो यावदर्थाङ्गचेष्टितः। ब्रह्मज्ञशैलवर्तित्व बोधिग्रन्थविवर्जनः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। निरुपानदपृष्ठाद्वा घोरारण्यचरो भ्रमः। शृङ्गगन्धांसहोऽसक्तो जडाङ्गीरसवर्तनः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। ऊर्ध्वरेता ब्रह्मचारी योगी योगज्ञसन्नतः। योगीन्द्रदुश्चराचार सौराष्ट्रजनपावनः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। लोचलोकमहानन्द साधु साधु प्रपूजितः। अनुच्चारित दुर्वाक्यो मधुराक्षरभाषणः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। त्यागिमान्यो महायोगी सदाश्चर्यक्रियस्थिरः। ध्याता ध्यातृमनोदर्शी मनस्वी मानदो मृदुः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। प्रश्नोत्तरपटुर्वेद तत्त्वज्ञो बुद्धिमान् बुधः। बुद्धवेक्षोत्सुकोऽनन्तः पत्रीलेखपटुप्रभुः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। प्रत्युत्तरज्ञातनिजैश्वर्यसाध्वतिमानितः। रामानन्दस्वामि भिक्षानन्दः साधु प्रियप्रियः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। बोधन्याप्तमहादीक्षो गुरुसेवा परोयमि। भक्तो नारायणमुनि सहजानन्द आत्मदृक्। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। गुरुमान्यो गुरुप्रेष्ठो गुरुवन्दिककृताञ्जलिः। गुरुवाज्ञाकृततत्पार्श्वो भवेशगमनक्रियः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। नारायणानन्दमतिः एकान्तिकमुनिप्रियः। वर्णेन्द्रो नैष्ठिकप्रेष्ठ एकान्तिकसदर्चकः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। यशस्वी भूरि तेजस्वी वैदिको ब्रह्मवर्चसी। सन्न्यायवर्ति निर्द्वेषो भक्तिहर्ष विवर्धनः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। गृहीतहितवाक् सर्व भूततत्त्वविदूहवान्। सत्यप्रियः सत्यपरो निष्कामनरवल्लभः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। अद्रोहकः सदोद्योगी षडूर्मी विजयक्षमः धर्मकार्यक्षिप्रकारी दीर्घदर्शी विचारवान्। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। देशकालाद्यविहत स्वस्वरूपाचलस्थितिः सत्तमोदमधृद्धक्षो विनीतस्मृतिमान् ऋजुः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। स्वच्छास्रव्यसनो व्यग्रो हिमानि पुरुषारुचिः अतिसर्वमतिर्वाग्मी सत्सङ्गिजनवल्लभः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। अप्रमत्तोऽतिप्रगल्भो नलसोऽन्यगुणग्रहः सदाचारप्रियः शुष्क ज्ञानिवादतमोरविः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। कृष्णार्पितान् गन्धानि देवता पितृयाजकः सत्यप्रश्नसमाधान विस्मापितसभाजनः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। अजातशत्रु समदृक् धर्मनिष्ठ महादरः अनसूयोचलप्रज्ञ कामशास्त्र विवर्जनः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। दीनाल्पविक्लवत्वेक्षा जाततीव्रव्यदाकुलः स्वधर्मादिगुणोपेत हर्यभक्तजनारुचिः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। सन्मण्डलावासरुचिः सन्मण्डलपरायणम् सच्छास्त्रनिन्दतत्यागी प्रशस्तार्थनिषेवकः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। सम्पदापत्समो मोक्ष भीषणः प्रतिभानवान् शुचिरः श्रुतसच्छास्त्रो नापमानितसज्जनः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। वाक्यार्थक्षिप्रविच्छत्रु मित्रदत्तः समोत्तरः अग्रायवस्त्वनाकाङ्क्षी नष्टवस्तुशुचोचितः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। यथोचितसमारम्भ सफलारब्धसत्क्रियः सच्छास्त्रानुगतप्रज्ञो दैवपितृस्वकर्मकृत। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। अपैशून्यकृतत्युत पापि संसर्गनादरः ब्रह्मनिन्दाश्रवखेद स्त्रीप्रसङ्गभृशारुचिः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। अकार्याचरणरहित समयोचितभाषणः निर्लज्जानत सद्विप्र गुरुदेव पदाम्बुजः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। मुक्तानन्दानुगस्तुष्टो गुणाब्धिसन्मनोहरः गुरुदत्तजनस्वाम्य सुरम्य विषयारुचिः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। गुरुयाचितभक्तान्त दुःखस्वप्राप्तिसत्वरः अतिमानुषसत्कर्म सुखसेव्योऽखिलेष्टदः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। प्रपन्नाभयदं श्रीमान् उत्तमोत्तमात्मवान् तापत्रियरुद्वार्थ सदसद्व्यक्तिवित्तमः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। सत्पतिः सर्वहितकृत् ज्ञानदो भवमोचकः भूरिप्रतापो निर्मोहो महाराजो नृपाचितः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। अत्युषो विकृतो जय्य शरण्यो भक्तवत्सलः अतर्क्यो नृपमोपारो प्रमादो व्यय उज्ज्वलः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। धर्मशंसी धर्महेतुर्वेदगूढातबोधकः कालमाया भयत्राता भक्तवर्मा सुमङ्गलः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। उपासनारीतिवक्ता ब्रह्मधाम प्रदर्शकः ब्रह्मभूतपरब्रह्मोपासनास्थापकोऽक्षरः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। गन्धर्वदर्पदलनो नैष्ठिकव्रतपोषकः अदीनदिव्यचरितो मनोनिग्रहयुक्तिदः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। वर्णीयोऽन्यदुःखज्ञ संसारार्णवनाविकः स्वामिनारायणो वाक्य सुधातर्पितसत्सवः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। विधवा स्पर्शदोषादि प्रख्यातोपशमस्थितिः प्रतिबिम्बांशवादादिमततूलदवानलः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। सबक्ति धर्मधर्माढ्य भक्तियोगप्रवर्तकः प्रोक्ता सद्देशकालादिदोषो निष्कपटप्रियः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। सद्देशकालादिगुण ज्ञापकः सत्प्रशंसकः स्वधर्मशिथिला प्रीति भक्तकल्पमहीरुहः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। धर्महीन ज्ञानभक्ति दोषभूयस्त्वबोधकः स्वधर्महीन पुरुष त्यागी सत्यप्रतिश्रुतः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। बहुनन्न शत्रु विषवादि पञ्चायतनमाननः विप्रापराह सहन सत्यसङ्कल्प आशुदः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। सान्वया धर्ममूलग्नो यज्ञकृद्ब्राह्मणप्रियः विष्णुस्वरूपाविष्कारो निर्मायः सर्वदर्शनः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। जनसाहस्रयुगपत् समाधिस्थितिकारकः शिक्षायातनरस्त्र्योघान्योन्यासम्मर्दसद्दशा। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। विप्रभोजनसंहृष्टो विप्रात्मा विप्रपूजितः वेदैकवेद्यो दिव्याङ्गो मेघचिद्दर्पभञ्जनः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। सर्वयोगकलोद्भासी स्वतन्त्रः सर्वविद्वशी कृष्णात्मा कृष्णहृदयो देशिको दिव्यदर्शनः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। गोलोकरमणो ब्रह्म क्रीडो वैकुण्ठनायकः अनेकमूर्तिरण्डस्थो बहिस्थो योगशिक्षकः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। पुरःसरो मनोवेग स्वनेतादर्शितामरः विष्णुयागसमारम्भ षण्मासाशितवाडवः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। नानादेशगतिर्नाना यज्ञकृद्भूरिदक्षिणः सद्यः समाधि सर्वात्मा निरीशमतखण्डनः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। अकार पञ्चकोच्छेत्ता धर्मसर्गप्रपोषकः आपीकृतान्तपरम पुण्यकीर्तिपृथुश्रवाः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। पुरुषोद्धवात्मसम्पोष्टा साध्वी धर्मप्रवर्तकः दैत्यांशगुरुखद्योत भास्करो धर्मधारकः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। लोभादिदोषगदिता तामसव्रतवर्जनः सुव्रतः सिद्धिदः सिद्धः सिद्धेश सिद्धिपोच्युतः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। कौलाद्वशापदः प्रोक्ता सुरलक्ष्मा सुरातिगः भुजङ्गनगरानन्दो निजभक्तस्तुतो महान्। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। अहिंसास्थापको भूरि निज तेजैश्वर्यप्रदर्शकः। दूरदेशस्थात्मभक्त दत्त साक्षात् स्वदर्शनः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। सच्छास्त्रोदित सत्कीर्ति आत्यन्तिकगतिप्रदः। पराल्पकोपकाराति स्मरण सर्वभाववित्। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। परापकार साहस्र विस्मृति कोमलान्तरः। पाषण्डरक्ष्यतात्मीयो दैत्यमोहनचेष्टितः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। अखण्डितार्षमर्याद परगुह्या प्रकाशकः। पात्रार्पित बहुद्रव्यो यथा युक्तोपदेशकः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। अविग्रह प्रियो वाणी दण्डपारुष्यवर्जितः। ब्रह्मण्यदेवो देवेज्यो दशरूपप्रदर्शकः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। अकुण्ठितवचादेश चारज्ञो नादृतो धतः। शिक्षार्थक्षणरुं नित्य मैत्रः सच्छास्त्र सङ्ग्रही। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। धर्मिपक्षः साधुसेवी पुण्यश्रवणकीर्तनः। प्रणतादिहर पूज्यो विषयासक्तनिन्दकः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। देहान्तसमय दत्तदिव्यस्वदर्शनः। यमदूताभितस्वीयो नरकार्तिनिवारकः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। सन्मार्गवर्तिताशेष स्वाश्रितः शीघ्रसिद्धिदः। अनाथरोगिवृद्धार्भ भिक्षुपोषणकारकः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। गूढाशयो गूढमन्त्र सर्वजीवाप्रतारकः। भक्ता सद्वासनोच्छेत्ता सदा ग्रहविवर्जनः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। पुष्यवर्गानुविहित तत्समानमिताशनः। आपत्कालात्यक्तनिज पञ्चकालार्चिताच्युतः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। योगेश्वरो मुनिपतिः नित्यमुक्तो महामुनिः। बौद्धादिनास्तिकमत खण्डनः पण्डितार्चितः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। अहिंसयज्ञप्रस्तोता वैष्णवक्रतुकारकः। मध्यमाससुरागन्धा घ्राणशुद्धिविधापकः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। भक्तोन्मत्तकलावादि पुरस्कृतगुणाधिकः। नानाभक्तजनानन्द सदसद्व्यक्तिदर्शकः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। रघुनन्दीशशापार्थ जनरक्षक उत्तमः। वेदविच्छास्त्रविद्वादि दुर्जेयो हितसंशयः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। खट्वाङ्गात्मा हृदम्भोज ध्येयो धातृमनोहरः। ज्योतिसंस्तोति रम्याङ्ग सुरेखारुणपत्तलः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। चार्वाङ्गुलीर्नखेन्वाली प्रभावरुतरुत्तमाः। पद्मकोशातिमृदुल चरणस्तुङ्गगुल्फकः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। रस्मजङ्घो वृत्तजानु समोरुसत्सितांशुकः। गम्भीरनाभिराजानु भुजस्ततभुजान्तरः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। कण्ठलम्बितहारालि कम्बुकण्ठोरुणाधरः। प्रफुल्लपद्मवदन कुन्ददन्तोमितस्मितः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। तिलपुष्पाभनाशान्त श्यामबिन्दुः समश्रवः। वामश्रवोऽन्तरः श्याम बिन्दुः पद्मदलेक्षणः। ॐ नमो भगवते श्री स्वामिनारायणाय। शिवाय नमः। विशालभालतिलकः सूक्ष्मवक्रशिरोरुहः क्षीरपटलसत्पुष्प पीडराजिस्वभक्तदुःख। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। अवतारी भयत्राता भयराजवरप्रदः कृतदुर्गपुरावास क्रोधयन्ताद्भुतक्रियः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। नानादेशप्रेषितस्व भक्तनाशितदुष्क्रियः असुरक्लिष्टसत्सङ्घ सान्त्वनः साधुवल्लभः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। सद्रोहि गुरुभूपाल शिक्षकक्ष्मेशराज्यदः गवेन्द्रार्जितपादाब्जो गवेन्द्रवरदो नगः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। भक्तत्रातोद्धव स्वामी सम्प्रदाय प्रकाशकः विप्रप्रशंसनस्तीर्थ विधिबोधक आर्तिर्थ। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। विप्रसन्तर्पणो नाना व्रतवक्ता महायशाः कौलोच्छिद्विजयो वर्ण्य विष्णुयागमहोत्सवः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। भक्तिगम्यो भक्तवशः कृतदिग्विजयोक्षयः भक्तिधर्मकृतानन्द सर्वमङ्गलदर्शनः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। उत्तमात्मा जया प्रेष्ठो ललितेष्टवरप्रदः मुकुन्द सेवा सन्तुष्टो जयानीतपयपिबः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। नारायणधृतामत्रो वासुदेवात्तचन्दनः गोपालमञ्जितामत्रो खण्डाप्तार्चनसाधनः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। उमानाथाप्तपुष्पादि जय प्रक्षालिताम्बरः ललिता संस्कृतानादि पञ्चाल्यालिप्तपाकभुः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। भवरामार्जितावास शिवोपानीतपादुकः जय गोविन्दाप्तवन्यो मय रामापिताम्बरः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। प्रयागोक्तपुराणादि निशा नित्यकथाधरः मुक्तब्रह्मस्तुतयशा प्रेमगीतगुणश्रुतिः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। महानुभावमुदित शुकरक्षितपुस्तकः आनन्दकल्पितावास सोमसूरादिपार्षदः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। यथारकारितात्मीय सेवनो भक्तकामधुक निबद्धोत्सवपर्यायो विजयोत्सवतोषितः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। अन्नकूटकृतानुज्ञो महासंभारहारकः भद्रदूताहूतभक्त पाकशालावलोकनः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। प्रत्युद्गतमुनिव्रातो मानिताखिलवैष्णवः सत्प्रीणनक्षणस्वापो दीपाली मङ्गलाप्लवः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। ब्रह्मक्षणाशु विहित नैत्यकोकिलधर्मविद चारुचक्रकपीठस्थ उत्तमक्ष्मेश पूजितः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। भक्तस्वेक्षा प्रदानोक्तो मय रामे क्षणस्मितः भक्तसम्प्रीणनद्रूत नूतनांशुकभूषणः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। अनर्घ्यपीतकौशेय परिधानविचक्षणः मुकुटाकृतिसम्बद्ध षोडशीर्षपटद्युतिः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। सस्वर्णबिन्दुकौसुम्भ सत्कञ्चुकधृतिप्रभः स्कन्धोल्लसद्धैमपट कटिबद्धारुणांशुकः। ॐ। नमो भगवते श्री स्वामिनारायणाय नमः। हैमाङ्गदलसद्बाहुः कर्णशोभितकुण्डलः कण्ठलम्बितसस्वर्ण मुक्ताहारालिशोभनः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। पञ्चसुवर्णकटक शृङ्खलाभकरद्वयः सद्रत्नखचितस्वर्ण मुद्रिकाशोभिताङ्गुलिः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। सत्केसरोर्ध्वतिलक सरक्ताक्षतचन्द्रकः अवतंसोल्लसत्कर्णश्चलत्कौसुमशेखरः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। सुगन्धिपुष्पहारालि दर्शनीयो मनोहरः गजेन्द्रगमनोकाङ्क्षु पञ्चद्वासास्मिताननः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। उच्चरम्यासनासीनो मुनिमण्डलमध्यगः सोमवर्मोद्धृतच्छत्रो मुकुन्दधृतनक्तकः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। अलय भृगुजिद्रत्न दण्डचामरवीजितः सूरनाञ्जार्तव्यजनो जपमालालसत्करः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। क्षीरचारुव्यजन करोत्तमकृतादरः शिक्षणानन्दितस्वीय श्रुतकीर्तिर्निजार्जितः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। विप्रसाकृतवित्तौघो दानशूरो निरेषणः उन्मत्तगङ्गाप्लवनो दीपावली महोत्सवः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। नित्यकर्मादरो नूत्न वसनो दीनवत्सलः सदर्चितोऽन्नकूटेक्षो रमारञ्जनभोजनः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। सदाशनो बद्धकटिः स्वभक्तपरिवेषणः भक्तभुक्तिक्षणानन्द सदानन्दो महाशयः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। सत्सङ्गदीपको भक्त शिक्षादक्ष उरुक्रमः धर्मरक्षाकरस्पर्श विवेको धर्मसिद्धिदः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। निष्कामसिद्धिदस्त्यागी सेव्यो द्वैतो जपप्रियः एकादशी व्रतविधि प्रवक्तैकादशीश्वरः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। प्रबोधनी व्रताचारो महादानप्रतोषितः मुनिप्रतोषो विदुर नीतिशास्त्रप्रशंसनः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। अक्षरस्थो मुनिव्रातस्तुतो योषितगणेडितः भक्त्येककोशो भक्त्यात्मा भक्तग्राममहोत्सवः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। भक्तालय पुरावासो भक्तसङ्गसुखप्रदः प्राप्तस्वबन्धुसन्मानो भूरितर्पितपार्षदः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। गङ्गार्पितफलाहारो भक्तसङ्गसमर्चितः नानादेशीय भक्तोघार्पितवित्तो गदानकृत। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। भक्तभ्रातृद्वयावास पर्यायकृतभोजनः दोलोत्सवविधानज्ञो नरनारायणार्चकः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। रङ्गक्रीडनकृन्मुक्त कामचारनिषेधकः स्त्रीपुंप्रसङ्गपुर्यापत् दर्शको धर्मदेशिकः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। साष्टाङ्गब्रह्मचर्यैक स्थापको धर्मवित्तमः गृहीतरनरस्त्र्यङ्ग स्पर्शदोषप्रकाशकः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। स्त्रीपुंसान्योन्यसंस्पर्श व्यवस्थाकृद्विदान्वरः आहारशुद्धिकृत्सद्य। पापनिष्कृतिकारकः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। वेदान्ततत्त्वप्रधन साङ्ख्ययोगार्थदर्शकः पदाम्बिकप्रियो तृष्णो गुणग्राही गुणप्रियः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। पुराणश्रवणोत्सौख्य पुराणविधिबोधकः श्रीमद्भागवतश्रोता श्रीमद्भागवतार्चकः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। श्रीमद्भागवताभिज्ञ श्रीमद्भागवतार्पकः श्रीमद्भागवतोत्कृष्ट पुरश्चरणकारकः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। जन्माष्टम्युत्सवापूर्ण जीववर्म मनोरथः कार्यायन नरानन्दो वास्तुवेश्मनिकेतनः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। सूरसम्भावनशाक संस्कारानन्दितस्वकः नागटङ्कजनप्रीत शुकप्रश्नकृतोत्तरः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। चान्द्रायणव्रताराध्य पञ्चालजनपावनः शिवरात्रिव्रताचार कृतदोला महोत्सवः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। द्वैताद्वैतार्थनिगम हार्दबोधि महोदयः दिव्याङ्गभक्तिधर्मादि रूपप्रेक्षयितामृतः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। हेमन्तार्चास्तुतिप्रीतो जीर्णदुर्गजनार्चितः कृततीर्थविधिर्विप्र भोजनो भूरितो भवः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। दुर्गभक्तादिसुखद कृतकृत्यो जगत्पतिः रहस्तो गूढसङ्कल्पो हरिमन्दिरकारकः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। महारम्भः सदा स्वस्थ कलिदोषहरोद्यमः कृतश्रीनगरावासो महासंभारसाधकः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। श्रीपुरेशाहितः सभ्य पूर्तकर्मप्रशंसकः नरनारायणाचा संस्थापकः पौरमानितः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। क्षेत्रमाहात्म्यगदिता महोत्सवविधापकः एकाह भोजिताशेष पौरविप्रौ बहुप्रदः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। पूजोत्सवव्यवस्थाकृत् गाङ्गेयप्रार्थितो मनुः भुजङ्गपुरभक्तादि प्रीतः पौरप्रपूजितः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। नरनारायणप्रतिष्ठापको विप्रपूजकः निबद्धोत्सवमर्यादो भक्ताभीष्टफलप्रदः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। मुक्तालयाक्षि पद्मार्क शिल्पि सन्मानकारकः लक्ष्मीनारायणाद्यर्चा स्थापकोचितभूसुरः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। मुक्तादिष्टोत्पतच्छेदश्चित्राचार्चा प्रवर्तकः द्वारिकापेशितः सूरत् तीर्थवास्यघदर्शकः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। सत्राता द्वारिकेशात्मा भक्तापदर्शनाक्षमः सच्चिदानन्दवरदो लक्ष्मीनारायणात्मकः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। वर्धितक्षेत्रमाहात्म्य तप्तमुद्राङ्कितस्वकः मुक्तात्मा त्रियुगोवादि चेतानुयुगसम्भवः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। असुराविदितेशत्व प्रकटेश्वरलक्षणः अन्तः संशयरुद्वार्तो दुर। दुराचारविमोचनः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। शस्त्रोधिषणाशस्त्र आसुरावेशकर्षणः लड्डुकादिष्टगणप सिन्दुरादिष्टमारुतिः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। वृत्तालयप्रियो धर्म जन्मार्जितसद्विजः महासभासनो दत्त विद्युपातसुतद्वयः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। पुत्रविन्यस्तगुरुत पुत्रसात्कृतसंश्रितः सदो विभक्तदेशादि सम आचार्यशिक्षकः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। भक्तिजन्माह भक्तौघ दर्पणश्चित्रिताधिपः नृपामात्यार्थितः पौर प्रीतो वटपुरागमः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। मन्त्रिप्रत्युद्गतो नाना वाद्यवादकसंवृतः सालङ्कारगजारूढश्चारुचामरवीजितः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। पावितजनव्रात सिंहजिनृपपूजितः स्वप्रतापपराभूत विद्वद्वैरिकृतानतिः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। सिंहजित्संशयच्छेत्ता भक्तिरीतिप्रदर्शकः रघुवीरार्पितस्वीय भूषावित्तनवांशुकः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। सर्वजीवहितः सर्व सच्छास्तरसदोहनः अनाकुलमना शिक्षा पत्रीलेखनकृत्स्वपुः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। सामान्यधर्मवचनो विशेषवृषवर्णनः निगमाद्यष्टसच्छास्त्रादिरुचि शास्त्रसारवित। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। विशिष्टाद्वैतमतदृक् साकार ब्रह्मवर्णनः रामानुजकृतग्रन्थ श्रुतिपाठप्रवर्तकः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। गृहीतविठलेशोक्तव्रतोत्सवविधिः यथाधिकार सद्धर्म वक्ता वैदिकसम्मतः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। शिक्षापत्री स्थापितस्वमाहात्म्य पाठसिद्धिदः सद्धर्मातिप्रवृत्तिच्छु शिक्षापत्रिप्रवर्तकः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। प्रमोदिताश्रितजनो नरनारायणेक्षणः महादोलोत्सवो योध्या प्रसादार्पितसद्वसुः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। गौरेयस्थापित श्रीमद् राधा मदनमोहनः पुत्रोपदिष्ट श्रीकृष्ण मन्त्रदीक्षा विधिक्रमः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। प्रोक्तदीक्षितसद्धर्म कृष्णपूजा विधापकः प्रोक्तापराध निर्हार क्षमासार सदर्शनः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। आचार्य पत्नी शिष्यत्व स्थापकः शिष्य शासनः पुत्रदत्त महादीक्ष पुत्रदीक्षितपुरुषः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। कुशादीक्षितयोष श्री राधाकृष्णेष्टदेवतः सत्सङ्गिधेय सन्मूर्ति एकान्तिकपरायणम्। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। पुत्रप्रोक्ताब्दिकाशेष व्रतोत्सव विधिक्रमः गोपालप्रश्नसंहृष्ट त्यागिधर्मोपदेशकः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। लोभोन्मूलनधीदाता कामोत्थलनयुक्तिदः दुर्जेयरसजिद्बोधो निस्नेहत्वविधापकः। ॐ नमो भगवते श्रीस्वामिनारायणाय नमः। मानसर्पविषत्राता कृष्णैकान्तिक प्रशंसनः। सधर्मज्ञानवैराग्य भक्तिबोधनपाटवः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। ज्ञानस्वरूपनिर्णेता नियन्ता पुरुषात्मकः। प्रकृतिशो महाकालो मायेशो व्याकृतात्मकः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। हिरण्यगर्भस्तत्त्वात्मा तत्त्वलक्षणलक्षकः। वैराजोऽखिल विश्वात्मा बुद्धिप्रेरक ईशिता। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। जीवेश्वर ब्रह्ममाया रूपयाथार्थबोधकः। निर्गुणो गुणवृत्तिघ्नो बद्धजीवविमोचनः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। भक्त्याराध्यो महादेवो ज्ञेयो ध्येयप्रकाशकः। शेषीकृताक्षरपर श्रीकृष्ण कालकालनः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। कृष्णसेवाहीनमुक्ति चतुष्केच्छापहापकः। आदिष्टसाङ्ख्यसिद्धान्तो निजज्ञानफलप्रदः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। दुष्यात्मकश्चतुर्वर्णाश्रमधर्मनिरूपकः। षट्कर्मविधिनिर्णेता गायत्री मन्त्रदैवतः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। स्मार्तवक्ता श्रौतवक्ता विप्रधर्मविशेषवित्। जीविकावृत्तिनिर्णेता हेयोपादेयबोधकः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। आशौचनिर्णयश्राद्ध विधिवक्ता विधिप्रियः। कलिहेयार्थ निर्णेता राजधर्मनिरूपकः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। पतिव्रता धर्मवक्ता विधवा धर्मरक्षकः। नानाव्रतसमाराध्य पूजा विद्युपदेशकः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। स्पर्शनिर्णयकृत्वान प्रस्थधर्मप्रदर्शकः। सन्न्यासधर्मगदिता साङ्गनिष्कृतिबोधकः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। जीर्णदुर्गस्थापितः श्री द्वारिकेशादिरात्मदः। ब्रह्मचारी धर्मवक्ता बृहद्धर्ममहादरः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। दुर्गालयस्थापितः श्री गोपीनाथोऽखिलार्थदः। साङ्गयोगोपदेष्टा पिण्डब्रह्माण्डनिर्णयः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। भूतस्वरूपनिर्णेता वायुभेदनिरूपकः। कालज्ञानवतो योग सिद्धिहेतुप्रदर्शकः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। शतानन्दस्तुतस्तुत्यो भक्तवाञ्छितपूरकः। शिक्षापत्री ग्रन्थनकः शिक्षापत्री विधिब्रुवः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। शिक्षापत्र्यर्थसन्तुष्टो लीलासन्दर्भकारकः। निर्वासनस्तिरोधान लीलासम्मोहितासुरः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। वैमानिकावृतोरिष्ट देववृन्दः समर्चितः। स्वार्चा प्रादुष्कृतैश्वर्यो दत्तप्रत्यक्षदर्शनः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। भक्तेक्षाहसितपुष्पाद्युपहर्तान्नभोजनः। क्षीरपो नीरपस्वोप याचकेष्टाशु सिद्धिदः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। पुत्रदो वित्तदो विद्याप्रदो वैरिभयापहः। अपमृत्युहरो भुक्ति प्रदो मुक्तिद आश्रयः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। ऐश्वर्यदो रोगहरो ज्ञान। ध्यानकृद्भक्तिदोऽधिपः। समाधिदस्तमोहर्ता सर्वमङ्गलमङ्गलम्। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। इत्येतत् श्रीहरेर्नाम्नां सहस्रं परिकीर्तितं स्वरूपगुणचारित्रानुबन्धीप्सितसिद्धिदम्। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। एतद्धि परमं स्तोत्रं सर्वमङ्गलसङ्गितम्। यः पठेन् शृणुयाद्वासौ नित्यं मङ्गलमाप्नुयात्। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। धर्मसर्गे मतिस्तस्य स्थिरा स्यान्मुक्तिदायिनी। जयेदधर्मसर्गं च बन्धहेतुं ससत्वरम्। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। मुक्तिं मुक्तिं तथैकान्त भक्तिं चास्य प्रभावतः। देहान्ते च हरेर्धाम गोलोकं प्राप्नुयाति सः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। तस्मादेतत् सदा भक्त्या पठनीयमिहोद्धवैः। भक्तैः पुंभिर्द्विजैः स्त्रीभिः सच्छूद्रैरपि दीक्षितैः। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। नैतत्फलाय दातव्यं न धर्मशिथिलाय च। न भक्ताय क्वचित् देयं देयं भक्ताय सर्वथा। ॐ नमो भगवते श्री स्वामिनारायणाय नमः। एतत् सदा मङ्गलकारि पुंसां तथाखिला मङ्गलनाशकारि स्तोत्रं भवत्युद्धववर्त्मभाजां यतोऽधिकं किञ्चन नास्ति पाठ्यम्। इति श्रीमदुद्धवसम्प्रदायाचार्यप्रवर श्री सहजानन्द स्वामी शिष्य शतानन्द मुनि विरचितं सर्वमङ्गलाख्यं श्रीहरिसहस्रनामस्तोत्रं सम्पूर्णम्।